జై శ్రీకృష్ణ. 1000 రోజుల తపస్సులో 948వ నామాన్ని చేరుకున్నాం. ఈరోజు అమ్మవారి పేరు కీరం బిభ్రతి. కీతి శబ్దం రాతీతి కీరహ అంటారు. అంటే కీ అనేటటువంటి శబ్దం చేస్తుంది కాబట్టి దానికి కీరం అని పేరు. ఏంటది? చిలక. చిలక అమ్మవారి చేతిలో ఉంటుంది. అంటే ఏంటి? వేదధ్వని చేస్తుందనమాట. కబ్రహ్మ కబ్రహ్మ కకారం బ్రహ్మని చెప్తుంది కాబట్టి ఆ బ్రహ్మని తెలియచేసేటటువంటి శబ్దాన్ని పలుకుతుంది. దాన్ని అమ్మవారు తాను తన చేత ధరించి ఉంటుంది అన్నమాట. అలాంటి నామం ఈరోజు నామాన్ని పలుకుదాం. అటు ఆండాల తల్లి చేతిలో ఉంటుంది చిలక, వాసవి అమ్మవారి చేతిలో ఉంటుంది, లక్ష్మీ అమ్మవారి చేతిలో కూడా ఉందని ఈరోజు నామాలలో మనకు అర్థమైపోయింది. ఇక నామాన్ని చిలక పలుకులు పలికినట్టుగా మనం కూడా పలుకుదాం అమ్మవారి నామాన్ని. ఓం కీరం బిభ్రత్యై నమః. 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 ఓం శ్రీయై నమః. జై శ్రీకృష్ణ. అంగం హరేః పులకభూషణమాశ్రయంతి భృంగాంగనేవ ముకులాభరణం తమాలం అంగీకృతాఖిల విభూతిరపాంగలీలా మాంగళ్యదాస్తు మమ మంగళదేవతాయాః. ముగ్ధా ముహుర్విదధతి వదనే మురారేః ప్రేమత్రపా ప్రణిహితాని గతాగతాని మాలాదృశోర్మధుకరీవ మహోత్పలేయా सा मे श्रियं दिशतु सागर सम्भवायाः. आमीलिताक्षम् अधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषम् अनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन् मम भुजङ्गशयाङ्गनायाः. बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः. कालाम्बुदानि ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्त जगतां महनीय मूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः. प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत् तदिह मन्थरमीक्षणार्थम् मन्दालसं च मकरालय कन्यकायाः. विश्वामरेन्द्र पद विभ्रमदानदक्षम् आनन्दहेतुरधिकम् मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदर सहोदरमिन्दिरायाः. इष्टाविशिष्टमतयोऽपि यया दयाद्रदृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टा पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः। दद्याद्दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दद्याद्दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाहः। गीर्देवदेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखर वल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्म फलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै। नमोऽस्तु देवी भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशौ कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम्। दिग्हस्तिभिः कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननीम् अशेषलोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरकरणे। नूपुरतरङ्गितैरपाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः। स्तुवन्ति स्तुतिविरमूभिरल्वघम् त्रयीमयीं त्रिभुवनमातरं रमाम् गुणाधिक गुरुतर भाग्य भागिनः भवन्ति ते भुवि बुध भाविता।